વિચારણીયમ ભવતિ કાવ્યશાસ્ત્રસ્ય મુખ્ય વિષયાઃ કે ભવંતિ. પ્રથમં ભવતિ કિં નામ કાવ્યમ. એતસ્મિન વિષયે પ્રાયઃ સર્વેષુ આચાર્યેષુ મતમતાંતરાણિ સંતિ. દ્વિતીયઃ કાવ્યશાસ્ત્રસ્ય વિષયઃ વર્તતે કાવ્યસ્ય આત્મા કઃ. કિં ચ કાવ્યસ્ય શોભાકરાઃ કે ભવંતિ. ચતુર્થઃ વિષયઃ કાવ્યમ કેન દૂષિતમ ભવતિ. પ્રાયઃ સર્વેહિ અપિ સાહિત્ય શાસ્ત્રીયૈહિ આચાર્યૈહિ એતેષામેવ વિષયાણાં દૃષ્ટ્યા કાવ્યસ્ય મૂલ્યાંકનં ક્રિયતે અથવા કાવ્યશાસ્ત્રસ્ય અપિ નિરૂપણં ક્રિયતે. તરે કિં નામ કાવ્યમ ઇતિ પ્રશ્ને સતિ અસ્માકં પુરતઃ ચત્વારઃ આચાર્યાઃ વર્તન્તે યૈઃ કાવ્યસ્ય લક્ષણાનિ પ્રદત્તાનિ સંતિ. પ્રથમં ભામહઃ શબ્દાર્થૌ સહિતૌ કાવ્યમ ઇતિ કાવ્યસ્ય લક્ષણં દદાતિ. તસ્ય તાત્પર્યમસ્તિ શબ્દાર્થૌ શબ્દઃ અર્થઃ ચ સહિતૌ મિલિત્વા કાવ્યમ કથ્યતે. તદનંતરં આચાર્ય મમ્મટઃ અપિ શબ્દાર્થૌ કાવ્યમ ઇતિ વર્ણતિ. કિંતુ શબ્દાર્થયોઃ કાનિચન વિશેષણાનિ મમ્મટાચાર્યેણ પ્રદત્તાનિ સંતિ. યથા અદોષૌ સગુણૌ ક્વચિત સ્પષ્ટ અલંકારરહિતૌ શબ્દાર્થૌ કાવ્યમ. અર્થાત્ શબ્દાર્થૌ અદોષૌ, શબ્દાર્થૌ સગુણૌ, શબ્દાર્થૌ ક્વચિત સ્પષ્ટ અલંકારરહિતૌ ઇતિ કાવ્યમ કથ્યતે. અનંતરં આચાર્ય વિશ્વનાથ કાવ્યસ્ય લક્ષણં દદાતિ. તત્ર તેન ઉક્તં રસાત્મકં વાક્યં કાવ્યમ. ચતુર્થ જગન્નાથ અસ્તિ. સહ રમણીયાર્થસ્ય પ્રતિપાદકઃ શબ્દઃ કાવ્યમ ઇતિ કાવ્યલક્ષણં દદાતિ. ચતુર્ણામપિ આચાર્યાણાં કાવ્યલક્ષણાનાં વયં તુલનાં કુર્મઃ. તત્ર પ્રાયઃ શબ્દાર્થૌ અથવા વાક્યં અથવા શબ્દઃ ઇત્યેવ કાવ્યમ ઇતિ ઉક્તમસ્તિ. શબ્દાર્થયોઃ અથવા વાક્યસ્ય અથવા શબ્દસ્ય વિશેષણાનિ સંતિ. યથા શબ્દાર્થૌ અદોષૌ દોષરહિતૌ સગુણૌ ગુણસહિતૌ. અથવા વાક્યમ કીદૃશમ રસાત્મકમ વાક્યમ. અથવા જગન્નાથાનુસારમ શબ્દઃ કાવ્યમ. કીદૃશઃ શબ્દઃ રમણીયસ્ય અર્થસ્ય પ્રતિપાદકઃ શબ્દઃ કાવ્યમ. તર્હિ એતદ વક્તુમ શક્યતે શબ્દાર્થૌ કાવ્યમ અથવા શબ્દાર્થયો શબ્દાર્થાભ્યાં નિષ્પન્નમ વાક્યમ કાવ્યમ અથવા રમણીયાર્થસ્ય પ્રતિપાદકઃ યઃ શબ્દઃ ભવતિ સઃ શબ્દઃ કાવ્યમ. અત્ર પ્રશ્નઃ ભવતિ કાવ્ય શરીરમ કિમ. યથા મનુષ્યાણાં શરીરમ પંચ મહાભૂતયુક્તમ ભવતિ તથૈવ કાવ્ય શરીરમ શબ્દાર્થાભ્યાં સંપદ્યતે. અતઃ માનવાનાં શરીરે યથા રક્તમ ભવતિ, અસ્થિનિ ભવંતિ, માંસમ ભવતિ, તથૈવ કાવ્ય શરીરે અપિ શબ્દઃ અર્થઃ ચ ભવેતામ. તરી મનુષ્યાણાં શરીરે યથા જીવાત્મા આત્મા મુખ્યઃ ભવતિ. આત્મના વિના માનવાનાં શરીરમ નિષ્ક્રિયમ ભવતિ, નિરર્થકમ ભવતિ.
तर्हि काव्यशरीरे आत्मा कः इति प्रथमः प्रश्नः अत्र उत्पद्यते। काव्यस्य आत्मा कः इति प्रश्ने प्रायः आचार्येषु मतान्तराणि सन्ति। तत्र काव्यस्य आत्मा रसः इति भरतमुनिः तथा तस्य अनुवर्तिनः आचार्याः उक्तवन्तः। भरतः, विश्वनाथः इत्यादयः आचार्याः काव्यस्य आत्मानं रसं मन्वते। तदनन्तरं भामहादयः केचन अलङ्कारवादिनः आचार्याः सन्ति। ते आचार्याः अलङ्कारः काव्यस्य आत्मा इति वदन्ति। वामनाचार्यः सः रीतिसम्प्रदायस्य प्रवर्तकः अस्ति। तस्य मतानुसारं काव्यस्य आत्मा रीतिः अस्ति। तदनन्तरं कुन्तकाचार्यः वक्रोक्तिसम्प्रदायप्रवर्तकः। तेन काव्यस्य आत्मा तत्त्वरूपेण वक्रोक्तेः स्वीकारः कृतः। वक्रोक्तिः काव्यस्य आत्मा। तदनन्तरम् आनन्दवर्धनाचार्यः भवति। सः काव्यस्य आत्मा ध्वनिः इति उद्घोषपूर्वकं वदति। काव्यस्य आत्मतत्त्वरूपेण तेन ध्वनेः स्वीकारः कृतः। अनन्तरम् आचार्यक्षेमेन्द्रः तेन औचित्यं काव्यस्य आत्मा इति वर्णितम्। एवम् आचार्याणां मतानुसारं षड् तत्त्वानि काव्यस्य आत्मतत्त्वरूपेण मतान्तरेण स्वीकृतानि सन्ति। यानि षड् तत्त्वानि सन्ति तेषां स्वीकर्तारः आचार्याः सम्प्रदाये अथवा सम्प्रदायविशेषे अन्तर्भवन्ति। रसः, अलङ्कारः, रीतिः, वक्रोक्तिः, ध्वनिः, औचित्यम् इति षड् सम्प्रदायाः साहित्यशास्त्रे प्रसिद्धाः सन्ति। तद्विषये अस्माभिः पूर्वं दृष्टमेव। प्रायः सर्वेषामपि आचार्याणाम् अथवा सहृदयानां मतानुसारं रसः अथवा रसध्वनिः काव्यस्य आत्मा भवितुं शक्नोति। तर्हि षट्सु सम्प्रदायेषु यदि वयं चिन्तयामः तर्हि रसः काव्यस्य आत्मा अथवा रसध्वनिः काव्यस्य आत्मा इति वक्तुं शक्यते। तर्हि काव्यस्य शरीरं, काव्यस्य आत्मा इति विषये अस्माभिः दृष्टम्। इदानीं प्रश्नः भवति काव्यस्य उत्कर्षकाः, अपकर्षकाः च के भवन्ति। एतस्मिन् सन्दर्भे विश्वनाथेन एका कारिका निरूपिता अस्ति। सा कारिका इत्थमस्ति, वाक्यं रसात्मकं काव्यं, दोषास्तस्यापकर्षकाः, उत्कर्षहेतवः प्रोक्ता गुणालङ्काररीतयः इति। तात्पर्यमिदमस्ति, रसात्मकं वाक्यं काव्यं कथ्यते, तस्य काव्यस्य उत्कर्षकाः धर्माः अर्थात् शोभाकराः धर्माः, काव्यस्य शोभावर्धकाः धर्माः के? गुणाः, अलङ्काराः, रीतयः च। काव्यस्य अपकर्षकाः के? अपकर्षकाः अर्थात् हानिकारकाः। तर्हि विश्वनाथेन तत्र उक्तं दोषास्तस्य अपकर्षकाः, काव्यस्य अपकर्षकाः हानिकारकाः, दोषाः कथ्यन्ते। इदानीं प्रश्नः भवति का रीतिः? उत्कर्षकतत्त्वेषु अस्माभिः दृष्टं काव्यस्य उत्कर्षकानि त्रीणि तत्त्वानि भवन्ति, गुणाः, अलङ्काराः, रीतयः। तत्र प्रथमं वयं रीतिविषये चिन्तनं कुर्मः। का नाम रीतिः? राजशेखरः स्वग्रन्थे काव्यमीमांसायां लिखति रीतिनिर्णयं सुवर्णनाभः। अर्थात् सुवर्णनाभ नामकः कश्चिदाचार्यः अस्ति, तेन रीतिविषये चिन्तनं कृतं स्यात्। किन्तु सम्प्रति सुवर्णनाभस्य कश्चिदपि ग्रन्थः उपलब्धः नास्ति।
वामनाचार्यः एव सर्वप्रथमः आचार्यः अस्ति येन काव्यस्य आत्मतत्त्वरूपेण रीतेः स्वीकारः कृतः पुनश्च रीतेः विशेषतया निरूपणमपि कृतम् वामनाचार्यः कथयति विशिष्टा पदरचना रीतिः विशेषः कः गुणात्मा अर्थात् गुणवती गुणसहिता गुणयुक्ता या विशिष्टा पदरचना शब्दानां रचना भवति सा रीतिः इत्कथ्यते इति वामनाचार्यस्य तात्पर्यम् विश्वनाथः रीतिलक्षणे कथयति पदसङ्घटनारीतिः अङ्गसंस्थाविशेषवत् उपकर्तृरसादीनाम् अर्थात् विश्वनाथस्य मतानुसारं रीतिः अङ्गेन सह सम्बद्धा अस्ति अङ्गम् अर्थात् शब्दः अर्थः च अर्थात् सा रीतिः अङ्गद्वारेण रसम् उपकरोति रसस्य उपकारं करोति तर्हि एवं वक्तुं शक्यते रीतिः अङ्गेन सह सम्बद्धा अङ्गद्वारेण रीतिः रसस्य उपकारं करोति आचार्यकुन्तकः तथा आचार्यमम्मटः रीतेः कृते नामान्तराणि अपि प्रयच्छन्ति कुन्तकः रीतेः कृते मार्ग इति शब्दस्य प्रयोगं करोति तत्र मम्मटाचार्यः रीतेः स्थाने वृत्तिः इति शब्दस्य प्रयोगं करोति अतः मार्गः वृत्तिः इति रीतेः नामान्तरम् एव इदानीं प्रश्नः भवति कति रीतयः वामनस्य मतानुसारं तिस्रः रीतयः सन्ति वामनस्य रीतिवर्गीकरणं गुणाधारितं भवति वामनस्य मतानुसारं ये दशगुणाः सन्ति ते दशगुणाः क्वचित् रीतौ अन्तर्भवन्ति वामनस्य मतानुसारं याः तिस्रः रीतयः सन्ति ताः इत्थं सन्ति वैदर्भी गौडीया पाञ्चाली च तत्र वामनाचार्येण उक्तं समग्रगुणा वैदर्भी समग्रगुणा अर्थात् समस्तगुणरहिता सहिता यस्यां रीतौ सर्वेऽपि गुणाः समाविष्टाः भवन्ति सा रीतिः वैदर्भी ओजः कान्तिमती गौडीया अर्थात् ओजो गुणः कान्तिः गुणः ताभ्यां युक्ता या रीतिः सा गौडीया अर्थात् समासबहुला अति उग्रपदा च रीतिः गौडीया रीतिः कथ्यते तृतीया रीतिः भवति पाञ्चाली माधुर्य सौकुमार्य गुणवती या रीतिः सा पाञ्चाली तात्पर्यमस्ति यद् माधुर्य सौकुमार्य नामकौ यौ द्वौ गुणौ वर्तेते ताभ्यां युक्ता अर्थात् असमासा मधुरपदा च रीतिः पाञ्चाली रीतिः कथ्यते एतस्मिन् सन्दर्भे आनन्दवर्धनः कथयति रीतयस्तु वैदर्भी प्रभृतयः तत्र टीकायाम् अभिनवगुप्तः लिखति दीप्त ललित मध्यम वर्णनीय विषयं गौडीय वैदर्भ पाञ्चाल देश हेवाक प्राचुर्य दृशा तदेव त्रिविधं रीतिः इति उक्तम् अर्थात् देशविशेषे दीप्त ललित मध्यम वर्णनीय ये विषयाः भवन्ति तेषां विषयानां निरूपकं यत् तत्त्वं तत् रीतिः इति नाम्ना कथ्यते तर्हि अयमत्र सारः दीप्तवर्णनीयविषयं गौडीयं ललितवर्णनीयविषयं वैदर्भं मध्यमवर्णनीयविषयं पाञ्चालम् इति अभिनवगुप्तस्य मतम् तस्मिन् सन्दर्भे एव मम्मटाचार्यः कथयति केषाञ्चिदेता वैदर्भी प्रमुखा रीतयो मताः अर्थात् मम्मटः रीतेः स्थाने वृत्तिः इति शब्दं प्रयुङ्क्ते मम्मटानुसारं तिस्रः वृत्तयः सन्ति उपनागरिका परुषा कोमला उपनागरिका वृत्तिः अर्थात् वैदर्भी रीतिः एव परुषा वृत्तिः अर्थात् गौडीया रीतिः एव किञ्च कोमला वृत्तिः अर्थात् पाञ्चाली रीतिः एव
तात्पर्यम् इदमस्ति यद् तिस्रः रीतयः एतेषाम् आचार्याणां मतानुसारं सन्ति। अयमत्र सारः यद् पदसङ्घटना विशिष्टा गुणवती पदानां या रचना भवति सा रचना रीतिः कथ्यते। रीतिः वृत्तिः मार्गः इति रीतेः पर्यायशब्दाः पर्यायवाचिनः शब्दाः सन्ति। वामनादीनां मतानुसारं तिस्रः रीतयः सन्ति। विश्वनाथस्य मतानुसारं चतस्रः रीतयः सन्ति। चतुर्थी रीतिः अस्ति लाटी। विश्वनाथः लाटी इति चतुर्थीं रीतिमपि स्वीकरोति। रीतयः अङ्गद्वारेण रसादीनाम् उपकारं कुर्वन्ति। इदानीं वयं गुणालङ्कारयोः भेदविषये चिन्तनं कुर्मः। काव्यस्य उत्कर्षकधर्मेषु गुणालङ्काररीतयः सन्ति। तेषु रीतेः विषये अस्माभिः दृष्टम्। इदानीं गुणालङ्कारयोः विषये चिन्तनं करणीयं। तत्र प्रथमः एव प्रश्नः भवति, कः गुणः कः च अलङ्कारः। गुणालङ्कारयोः मध्ये कश्चित् भेदः अस्ति अथवा नास्ति। तर्हि पट्टोद्भटः अथवा उद्भटः नामकः कश्चित् आचार्यः अस्ति। यः आचार्यः भामहस्य काव्यालङ्कारस्य उपरि टीकां लिखितवान् अस्ति। तेन लिखितं गुणालङ्कारयोः मध्ये कश्चिदपि भेदः नास्ति, अर्थात् यः गुणः स एव अलङ्कारः इति मतमस्ति भट्टोद्भटस्य। किन्तु गुणालङ्कारयोः भेदविषये सर्वप्रथमं वामनाचार्यः लिखति, काव्यशोभायाः कर्तारो धर्माः गुणाः तदतिशयहेतवस्तु अलङ्काराः। अर्थात् काव्यशोभायाः उत्पादकाः ये धर्माः भवन्ति ते गुणाः कथ्यन्ते। तदतिशयहेतवः अर्थात् गुणैः उत्पादितायाः शोभायाः वर्धकाः अलङ्काराः कथ्यन्ते। अलङ्काराः साक्षात् काव्यं न उपकुर्वन्ति, काव्यस्य शोभां साक्षात् न वर्धयन्ति, किन्तु गुणैः उत्पादितामेव शोभाम् अलङ्काराः वर्धयन्ति इति वामनाचार्यस्य मतम् अस्ति। पूर्वे नित्याः, पूर्वे अर्थात् गुणाः, गुणाः नित्याः सर्वदा काव्ये भवन्ति एव, किन्तु अलङ्काराः अनित्याः। अलङ्काराणां स्थितिः काव्ये वैकल्पिकतया भवति। तर्हि साररूपेण अत्र अस्माभिः लिखितमस्ति, काव्यशोभायाः कर्तारः गुणाः, गुणैः उत्पादितां शोभाम् अलङ्काराः वर्धयन्ति, अर्थात् अलङ्काराः साक्षात् शोभां न कुर्वन्ति। किञ्च गुणाः नित्याः सन्ति, अपरिहार्याः अनिवार्याः सन्ति, किन्तु अलङ्काराः वैकल्पिकाः वर्तन्ते। गुणालङ्कारयोः भेदविषये आनन्दवर्धनेन अपि उक्तं, तमर्थम् अवलम्बन्ते येऽङ्गिनं ते गुणाः स्मृताः अङ्गाश्रितास्त्वलङ्कारा मन्तव्याः कटकादिवत् इति। अस्य तात्पर्यं भवति यत् प्रधानभूतस्य आत्मभूतस्य अर्थस्य आश्रिताः ये धर्माः भवन्ति, आत्मना सह सम्बद्धाः ये धर्माः भवन्ति ते गुणाः कथ्यन्ते, तथा अङ्गेन सह सम्बद्धाः ये धर्माः भवन्ति, शरीरेण सह सम्बद्धाः ये धर्माः भवन्ति ते अलङ्काराः कथ्यन्ते। विशेषतया अत्र लिखितमस्ति, यथा मनुष्याणां दया करुणादयः धर्माः आत्मनः भवन्ति, तथैव काव्ये आत्मनः रसादिध्वनेः धर्माः गुणाः कथ्यन्ते। तथा यथा हारकङ्कणादयः अलङ्काराः शरीरस्य शोभां कुर्वन्ति, तथैव काव्ये अलङ्काराणां स्थितिः भवति। अस्माकं शरीरे हारः कङ्कणः कङ्कणम् अथवा नासिकादीनां यानि आभूषणानि भवन्ति
तानि आभूषणानि केवलं शरीरस्य एव शोभां वर्धयन्ति। तथैव काव्ये अपि ये अलंकाराः भवन्ति ते अलंकाराः काव्यशरीरस्य शोभां वर्धयन्ति न तु काव्यात्मनः। किन्तु साक्षात् न परंपरया एते अलंकाराः अपि काव्यात्मनः शोभां वर्धयन्ति। आचार्य मम्मटस्य मतानुसारं ये रसस्यांगिनो धर्माः शौर्यादय इवात्मनः उत्कर्ष हेतवस्ते स्यु अचल स्थितयो गुणाः इति मम्मटाचार्येण उक्तं। तात्पर्यं तस्य अस्ति यथा मानवानां आत्मनः शौर्यादयः धर्माः उत्कर्ष हेतवः भवन्ति अचल स्थितयः च भवन्ति तथैव काव्यात्मनः रसादेः उत्कर्ष हेतवः अचल स्थितयः च माधुर्यादयः गुणाः भवन्ति। कथनस्य आशयः अस्ति यत् मानवानां आत्मना सह सम्बद्धाः शौर्यादयः शौर्यं करुणा दया इत्यादयः धर्माः भवन्ति। करुणादिभिः धर्मैः मानवस्य उत्कर्षः भवति। पुनः एते धर्माः अचलस्थितयः सर्वदा एव तिष्ठन्ति। तथैव काव्ये अपि रसादेः उत्कर्षहेतवः ये धर्माः सन्ति ते गुणाः कथ्यन्ते। अलङ्काराः उपकुर्वन्ति तं सन्तं ये अङ्गद्वारेण जातुचित् भारादिवदलङ्कारास्तेऽनुप्रासोपमादयः। अत्र मम्मटाचार्येण उक्तं जातुचित् अर्थात् कदाचित् अलङ्काराः काव्यस्य उत्कर्षं कुर्वन्ति कदाचित् न अपि कुर्वन्ति। अलङ्काराः वैकल्पिकरूपेण काव्ये भवन्ति क्वचित् अलङ्काररहितेऽपि न क्वचित् स्फुटालङ्कारविरहेऽपि न काव्यत्वहानिः इति तेन एव उक्तम्। काव्ये अलङ्काराणां त्रिधा स्थितिः भवति मम्मटस्य मतानुसारं। तत्र प्रथमा स्थितिः अस्ति यत्र रसः तत्र कदाचित् अलङ्काराः उपकारकाः। अर्थात् यस्मिन् काव्ये रसः भवति तत्र अलङ्कारः अपि भवति, रसः अलङ्कारः च उभौ अपि वर्तेते। किन्तु कुत्रचिदेव अलङ्काराः रसस्य उपकारकाः भवन्ति। द्वितीया स्थितिः अस्ति यत्र रसः तत्र कदाचित् न उपकारकाः। अर्थात् यत्र रसः अस्ति किन्तु अलङ्कारः तत्र रसस्य उत्कर्षं न अपि कुर्वन्ति, एषा द्वितीया स्थितिः। तृतीया स्थितिः अस्ति यत्र न रसः तत्र उक्तिवैचित्र्यसाधकाः अलङ्काराः। यत्र रसः नास्ति तत्र अलङ्काराः केवलम् उक्तिवैचित्र्यसाधकाः एव भवन्ति, अलङ्कारैः तत्र किमपि प्रयोजनं नास्ति इति तात्पर्यम्। इदानीं प्रश्नः भवति कति गुणाः। तर्हि प्रथममेव वामनाचार्यस्य मतं पश्यामः। वामनस्य मतानुसारं दश शब्दगुणाः दश अर्थगुणाः च सन्ति। ते गुणाः इत्थं सन्ति ओजः प्रसादः श्लेषः समता समाधिः माधुर्यं सौकुमार्यम् उदारता अर्थव्यक्तिः कान्तिः इति। एतेषां दशगुणानां लक्षणानि अपि वामनेन तत्र स्वग्रन्थे काव्यालङ्कारसूत्रवृत्तौ प्रदत्तानि सन्ति। किन्तु मम्मटाचार्यः वामनस्य मतं खण्डयति। दशगुणानां स्थाने सः त्रीन् गुणान् एव स्वीकरोति। कथं सः खण्डनं करोति इति अत्र साररूपेण प्रदत्तमस्ति। यथा वामनोक्ताः ये गुणाः सन्ति तत्र श्लेषः समाधिः औदार्यं प्रसादश्च इति गुणाः ओजसि अन्तर्भवन्ति। वामनोक्तं यद् माधुर्यम् अस्ति तद् माधुर्यं मम्मटस्य अपि अनुमतमेव। वामनोक्ता या अर्थव्यक्तिः अस्ति सा अर्थव्यक्तिः मम्मटाचार्य उक्ता ये उक्ते प्रसादे अन्तर्भवति। अर्थात् ओजः माधुर्यं प्रसादः इति त्रयः गुणाः मम्मटाचार्यस्य अभिमताः
सन्ति तेषु एव गुणेषु वामनाचार्य उक्तानां श्लेष समाधि औदार्य प्रसाद माधुर्य अर्थव्यक्ति गुणानां समावेशः भवति। वामनाचार्येण या समता उक्ता सा समता कुत्रचित् दोषरूपा भवति, अतः तस्याः समतायाः गुणत्वं नास्ति। किंच कष्टत्व दोषस्य अभावे वामनोक्तं सौकुमार्यम्, अतः तस्य सौकुमार्यस्य अपि गुणत्वं नास्ति। किंच ग्राम्यत्व दोषस्य अभावे वामनोक्ता कान्तिः। एवं मम्मटाचार्यः केवलं त्रीन् एव गुणान् स्वीकरोति, वामनोक्तानां गुणानां कुत्रचित् खण्डनं करोति, कुत्रचित् समावेशं करोति। मम्मटाभिमताः त्रयः गुणाः सन्ति, माधुर्यम् ओजः प्रसादश्च। किं नाम माधुर्यम्? माधुर्यगुणः कः? अत्र उच्यते संभोगशृङ्गार करुण विप्रलम्बशृङ्गार शान्तरसेषु क्रमेण माधुर्यगुणस्य आधिक्यं भवति। माधुर्यगुणस्य स्थितिः एतेषु चतुर्षु रसेषु क्रमेण अधिकतया भवति। माधुर्यगुणस्य रचनायां कीदृशाः वर्णाः भवन्ति? तत्र उच्यते ट ठ ड ढ इत्यादीन् कठोरवर्णान् त्यक्त्वा मधुरकोमलवर्णाः माधुर्यगुणस्य अभिव्यञ्जकाः सन्ति। माधुर्यगुणस्य रचना असमासा अर्थात् समासरहिता अथवा अल्पसमासा अल्पसमासयुक्ता रचना माधुर्यगुणस्य अभिव्यञ्जिका भवति। ओजः ओजः इति गुणस्य स्थितिः वीरे विभत्से रौद्रे इति त्रिषु रसेषु क्रमेण आधिक्येन भवति। यत्र वीररसः तत्र ओजोगुणः, यत्र विभत्सः अथवा रौद्रः तत्रापि ओजोगुणः भवति। ओजोगुणस्य रचनायां कठोरवर्णाः भवन्ति, उपरि अधः च रेफयुक्ताः वर्णाः भवन्ति। एतैः वर्णैः ओजोगुणस्य अभिव्यक्तिः क्रियते। ओजोगुणस्य रचना उद्धता अर्थात् अतिसमासयुक्ता गाढबन्धयुक्ता भवति। एवम् ओजः अथ प्रसादः। प्रसादगुणस्य स्थितिः प्रायः सर्वेषु रसेषु तथा सर्वासु रचनासु भवितुं शक्नोति। ये शब्दाः श्रुतिमात्रेण एव अर्थबोधकाः सन्ति, शब्दस्य श्रवणमात्रेण अर्थज्ञानं भवति, सा रचना प्रसादगुणस्य कथ्यते। एवम् अस्माभिः त्रयः गुणाः दृष्टाः। के अलङ्काराः? रीतिविषये चर्चा अस्माभिः कृता, गुणविषये अपि अस्माभिः चर्चा कृता, इदानीम् अलङ्काराणां विषये चर्चां कुर्मः। तत्र वामनः कथयति तदतिशयहेतवस्तु अलङ्काराः, अर्थात् गुणैः या शोभा उत्पादिता तस्याः शोभायाः वर्धकाः अलङ्काराः कथ्यन्ते। आनन्दवर्धनः कथयति अङ्गाश्रितास्त्वलङ्काराः मन्तव्याः कटकादिवत्, अर्थात् अङ्गेन सह सम्बद्धाः शरीरेण सह सम्बद्धाः अलङ्काराः सन्ति, यथा हारकङ्कणादयः अलङ्काराः शरीरस्य शोभां कुर्वन्ति, तथैव काव्ये उपमा अनुप्रासादयः अलङ्काराः काव्यस्य शोभां कुर्वन्ति। मम्मटाचार्यस्य मतानुसारम् उपकुर्वन्ति तं सन्तं ये अङ्गद्वारेण चातुचित् हारादिवदलङ्कारास्तेऽनुप्रासोपमादयः। एषा कारिका अस्माभिः पूर्वमपि चर्चिता, अतः तस्याः विषये अधिकं न उच्यते। साररूपेण कथयामः चेत् अलङ्काराः शब्दार्थयोः शोभां वर्धयन्ति, साक्षात् काव्यस्य शोभाकराः न अपि तु परम्परया काव्यस्य शोभां वर्धयन्ति। कतिविधाः अलङ्काराः?
एते अलंकाराः कति विधाः भवन्ति? तत्र आचार्यैः प्रायः त्रिविधाः अलंकाराः उक्ताः, शब्दालंकाराः, अर्थालंकाराः तथा उभयालंकाराः। शब्दालंकाराः अर्थात ये शब्दानां शोभां वर्धयन्ति तथा शब्द परिवर्तन असहाः, यत्र शब्दस्य परिवर्तनं कर्तुं न शक्यते। यदा शब्दस्य परिवर्तनं कुर्मः तदा अलंकारस्य नाशः भवति, सः अलंकारः शब्दालंकारः कथ्यते। इतोपि स्पष्टतया वदामः चेत् शब्दस्य परिवर्तने सति अलंकारस्य नाशः, सः शब्दालंकारः। शब्दालंकारः अनुप्रासः, यमकम् इत्यादयः भवन्ति। अर्थालंकारः ये अर्थस्य शोभां वर्धयन्ति, ते अलंकाराः अर्थालंकाराः कथ्यन्ते। अर्थालंकारे अथवा अर्थालंकारयुक्ते पद्ये शब्दपरिवर्तनं कर्तुं शक्यते, यथा चन्द्रः इत्यस्य स्थाने शशि इति शब्दस्य प्रयोगं कुर्मः तत्रापि अलंकारस्य नाशः न भवति। एते अलंकाराः अर्थालंकाराः कथ्यन्ते। उपमा, उत्प्रेक्षा, रूपकम् इत्यादयः अलंकाराः शब्द अर्थालंकाराः सन्ति। केचन अलंकाराः उभयालंकाराः सन्ति, अर्थात् उभयोः शब्दार्थयोः शोभां वर्धयन्ति, ते उभयालंकाराः कथ्यन्ते। उभयालंकारे कुत्रचित् शब्दस्य परिवर्तनं कर्तुं शक्यते, किन्तु कुत्रचित् शब्दस्य परिवर्तनं कर्तुं न शक्यते। यथा शब्दश्लेषः, अर्थश्लेषः इति श्लेष अलंकारस्य निरूपणं आचार्य मम्मटेन कृतमस्ति, सः श्लेषः उभयालंकारे अन्तर्भवति। एवं रीतयः, गुणाः, अलंकाराः काव्यस्य उत्कर्षकाः धर्माः कथ्यन्ते। रीतयः, अलंकाराः च अङ्गद्वारेण काव्यस्य उपकारकाः सन्ति, किन्तु गुणाः साक्षात् काव्यस्य आत्मनः एव उपकारकाः सन्ति, काव्यस्य आत्मनः उत्कर्षं कुर्वन्ति। काव्यस्य उत्कर्षकधर्मेषु एतेषां त्रयाणां चर्चा अस्माभिः कृता। इदानीं काव्यस्य अपकर्षकाः, तर्हि अपकर्षकः दोषः इति अस्माभिः उक्तम्। कः दोषः? तत्र मम्मटाचार्यस्य एकां कायिकां पश्यामः, मुख्यार्थहतिर्दोषो रसश्च मुख्यस्तदाश्रयाद् वाच्यः उभयोपयोगिनः स्युः शब्दाद्यास्तेन तेष्वपि सः, हतिः अपकर्षः इति मम्मटाचार्येण उक्तम्। तात्पर्यम् एतदस्ति यत् मुख्यार्थस्य अर्थात् रसस्य अपकर्षः, अपकर्षः अर्थात् हानिः, दोषः कथ्यते। यत्र रसस्य हानिः भवति सः दोषः। रसः अर्थद्वारा अनुभूयते, यदा अस्माकम् अर्थज्ञानं भवति तदा एव रसस्य अनुभूतिः भवति, किन्तु यत्र अर्थस्य हानिः अस्ति तत्र रसस्य अपि हानिः, अर्थात् अर्थस्य अपकर्षः अपि दोषः कथ्यते। अर्थबोधनम् अपि शब्दद्वारेण एव भवति, यत्र शब्दे दोषः अस्ति तत्र अर्थज्ञानं न भवति, यत्र अर्थज्ञानं न भवति तत्र रसः अपि न अनुभूयते, अर्थात् शब्दे दोषः यः भवति, शब्दस्य या हानिः भवति तत्रापि दोषः कथ्यते। यथा मानवेषु काणत्व, खञ्जत्व इत्यादि दोषाः बाह्याः, किन्तु क्रूरता, पिशुनता इत्यादि दोषाः आन्तरिकाः भवन्ति, किन्तु एते सर्वेपि बाह्यदोषाः, आन्तरिकदोषाः सर्वेपि मिलित्वा परम्परया मानवस्य एव अपकर्षं कुर्वन्ति। तथैव काव्ये बाह्यदोषाः तथा आन्तरिकदोषाः मिलित्वा परम्परया रसस्य एव अपकर्षं कुर्वन्ति। कति दोषाः? तत्र कथ्यते दोषाः मुख्यतया पञ्चविधाः सन्ति, पददोषाः, पदांशदोषाः, वाक्यदोषाः, अर्थदोषाः, रसदोषाः। सर्वेपि दोषाः परम्परया मिलित्वा अङ्गीभूतं रसमेव
दूषयन्ति। पदः अर्थात् शब्दः, शब्दस्य दोषः, शब्ददोषः अथवा पददोषः कथ्यते। यथा श्रुतिकटु इति यः दोषः अस्ति, सः दोषः पददोषः। पदस्य अंशः पदांशः, पदांशस्य दोषः पदांशदोषः कथ्यते। तत्रापि श्रुतिकटु दोषः अस्ति, तादृशः अन्ये अपि दोषाः सन्ति। वाक्यस्य अर्थघटने कष्टकराः वाक्यदोषाः कथ्यन्ते। यथा प्रतिकूलवर्णप्रयोगः, प्रतिकूलवर्णानां प्रयोगेण वाक्ये अपि अर्थघटनं भवितुं न शक्नोति, अतः सः वाक्यदोषः। अर्थबोधने संशयोत्पादकाः अर्थदोषाः भवन्ति। यदा वयं किमपि काव्यं पठामः तत्र अर्थबोधने अपि अस्माकं संशयः जायते, सः अर्थदोषः। यथा अपुष्टार्थः, कस्मिंश्चित् वाक्ये अर्थस्य पुष्टिः न भवति, तर्हि तत्र अपुष्टार्थः दोषः कथ्यते। एते अर्थदोषाः। रसास्वादे साक्षात् विघ्नकराः रसदोषाः कथ्यन्ते। यथा प्रतिकूलविभावग्रहणम्, यथा शृङ्गाररसस्य चित्रणे श्मशानादीनां विभावानाम् अथवा राक्षसादीनां ग्रहणं न कर्तव्यं, तेन रसस्य आस्वादने विघ्नं भवति। तथैव योग्यरसस्य योग्यविभावाः भवन्ति। यत्र रसे विभावैः अथवा अयोग्यैः विभावैः रसानुभूतौ कष्टम् उत्पाद्यते, सः रसदोषः। एवं साक्षात् अथवा परम्परया ये रसस्य अपकर्षं कुर्वन्ति, रसस्य हानिं कुर्वन्ति, ते दोषाः कथ्यन्ते। तथा दोषरहितं यद् काव्यं भवति तदेव काव्यं सहृदयानां प्रियं भवति। अत एव मम्मटाचार्येण उक्तम् अदोषौ शब्दार्थौ काव्यम्। काव्ये यावत् शक्यं दोषाः परिहार्याः, दोषाः न भवेयुः, तथा काव्यं करणीयम्। तथैव पामहेन अपि उक्तं नाकवित्वम् अधर्माय मृतये दण्डनाय वा कुकवित्वं पुनः साक्षात् मृतिमाहुर्मनीषिणः। यत्र ये कवयः दोषान् कुर्वन्ति, तस्माद् वरमस्ति यद् वयं काव्यमेव न कुर्मः। उक्तं भामहेन नाकवित्वम् अधर्माय, वयं काव्यं न लिखामः तत्र कोऽपि अधर्मः नास्ति, वयं काव्यं न लिखामः तत्र मृत्युदण्डः नास्ति अथवा अन्यः अपि दण्डः नास्ति, किन्तु वयं काव्यं कुर्मः, तद् काव्यं दुष्टं भवति, कुकाव्यं भवति, तद् कुकाव्यलेखनमेव लेखकस्य कृते मृत्युः कथ्यते। अतः अस्माकं काव्यं दोषरहितं गुणालङ्काररीतिसहितं स्यात्। गुणालङ्काररीतयः काव्यम् उपकुर्वन्ति, दोषाः काव्यस्य अपकारं कुर्वन्ति। एवम् अस्माकं व्याख्यानस्य एषः विषयः अत्र पूर्णतां गच्छति। जयतु सोमनाथः।